भविष्यपुराणं प्रतिसर्गपर्व चतुर्थः त्रयोविंशोऽध्यायः वैक्रमीय द्वाविंशताब्द्यां किल्किलायां भूतं नन्दिशिशो नन्द्युत्पात्ति वैक्रमीय वैक्रमीयसप्तविंशतिशताब्द्यां वैदिकधर्मप्रवर्तके तीर्यक्षेत्रोद्धार कपुष्यमित्र राजोत्पत्तिवृत्तान्तवर्णनं तदनन्तरमेकत्रिंशताब्द्यां भ्रष्टाचारवृत्तान्तवर्णनं गुर्जरदेशे संवहावर्तक सोमनाथ राजोत्पत्तिवृत्तान्तः राहुराज्ये महमदीये मतप्रचारवृत् सर्वभौमौ म्लेच्छमयत्ववृत्तान्तवर्णनम् सोतोवच वैक्रमे राज्यविगते चतुष्षष्ट्युत्तरं मुणे द्वाविंशदब्दशतकं भूतनन्दिस्तदा नृपः कुबेर धनधान्यसमन्वितान् सार्धलक्षान् कलैर्घोरैर्जित्वा तान् युद्धकारिणः किल्किलायां स्वयं राज्यं नागवंशैश्चकारः आग्नेयां दिशि विख्याता पुण्डरीकेन निर्मिता पुरी किलानाम किला नाम त्र राजा भभुवा हा पुंडरीका दयोनागास तस्मिन राज्यम प्रशासति गे गे जनहिसर्वे पूजनीय पूजनीया स्वाहा स्वधा वशट्कारों देव पूजा मही त्यक्त्वा देवानों पगम्यम संस्थिता मेरो मूर्धन्य शक्राज्ञया कुबेरस्तु शोकधान्यं समन्ततः यक्षये षडं शानादाय देवेभ्य प्रदधौ प्रभोः मणिस्वर्णादिवस्तूनि मौनराज्येषु याणि वै दत्तानि तानि कोशेषु उन्हर देवश चकारा तेन मंडली कंपदम्ते न सत्कर्तम भोत्ते नंदीना ततो राजा शिशो नंदेर भभोवा हा नागा पूजा पुरस्कृत्ये तेरस्कृत्ये सुरान यशोनन्दिस्ततोनुजः भ्रात्रासनं स्वयं प्राप्तो नागपूजापरायणः पञ्चविंशतिवर्षाणि स च राज्यमचीकरत् ततस्तनयो राजा स बभोवप्रवीरकः एकादशाब्दं तद्राज्यम् कर्म भूम्यां प्रकृतितम् कदाचित्सच बाखली के सेन्यासर्द मागता ह तत्र तेरभव युद्धम् पैशाचयर लेच्चधरुनि मासमात्रांतरेम लेच्छा लक्ष्य संक्याम्रतिमगता तथा शष्टिसहस्राश्च नागभक्ता गताः वादलो नाम तदराज रामजस्तो महाबलः यशो नन्दि नमहुये ददौ जालवतीं सुतां गृहीत्वां लिच्छराजस्य सुतां येह मुपागतः गर्भो जातस्ततस्य भभूवत्तनयो बलि बाह्लिको नाम विख्यातो नागपूजनतत्परः तदन्वये नृपजाता जाता त्रयोदश त्रयोदशचतुश्शतानि वर्षाणि कृत्वा राज्यमृतिं गताः अयोमुख्ये च बाह्लिके राज्यम तदा पित्रोगणः सर्वे कृष्णचैतन्यमाययोः नत्वोचोर्वचनं तत्र भगवन् शृणो मे वचः वयं पित्रोगणभूपैर्नागवंश्यैर्निराकृताः श्राद्धतर्पणकर्माणि तैर्वयं वर्धिताः सदा वृद्धा सोमवृद्धेस्ततो देवाश्च वर्धनाः देववृद्धा लोकवृद्धेस्तस्माद्ब्रह्मा प्रजापतिः ब्रह्मवृद्धात् परं हर्षं गेहे गेहे जने जने अतोऽस्मान् रक्ष भगवन् प्रजापाहि सनातनी इति श्रुत्वा वचस्तेषां यज्ञांशो भगवान् हरिः पुष्यमित्रं धर्मपरम् आर्यवशविवर्धनम् जातमात्र स वै बालः निर्योनि अयोनिर्योनिभूतां स्तान् अयोमुखपुरःसरान् देशान्निराकृत्य स्वयं राज्यं गृहीतवान् यत् शिवां शतो जातो विक्रमो नाम भूपतिः शकान् गन्धर्वपक्षीयान् जित्वा पूज्यो भुवः नागपक्षां गोलकास्यान् भयङ्करान् पुष्यमित्रस्तदा जित्वा सर्वपूज्य भवद्भुवि सप्तविंशच्छतं वर्षं द्विसप्तत्युत्तरं तथा राज्यं विक्रमतो जातं समाप्तिमगमत्तदा पुष्यमित्रे राज्यपदं प्राप्ते समभवत्तदा शतवर्षं राज्यपदं तेन धर्मात्मना धृतं योध्यामथुरमाया काशी काञ्ची ह्यवन्तिका पुरे द्वारवती तेन राज्ञा च पुनरुद्धृताः कुरु शुकरपद्माणि क्षेत्राणि विविधानि च नहीं मिश्रत पल वृंदानाम भूतले नानातीर्थानी ते नहीं वे स्थापितानी समंतता तदा कलीसे गंधर्वों देवता पित्रो दोषका ह ब्राह्मणम् पुष्य मित्रे न त्वोवाच प्रियं वाक्यं शृणु भोप दयापर आर्यदेशे पितृगणाः भुजार्हा श्राद्धतर्पणैः अज्ञानमिति तज्ञेयभुवि यत्पितृपूजनं मृतयेतु नरभूमौ पूर्वकर्मवशानुगाः भवन्ति देहवन्तस्ते चतुराशीति लक्षधा लक्षाधा चत्मना मया देवेन पित्रपोजा विनिर्मिता ब्रताश्रमं ब्रताकर्मं रोनाम्च पित्रपोजनम् इति श्रुत्वा वचो घौरम् विहस्याहं महीपति हि भवान्मुर्का महामुड़ा नज्ञानीशे परम फल भुवर्लोक नृष्टा शून्य भूत भस्वरा ये तो वै पितृगण पिंडरोप विमानगा सत्पुत्र विधानी न पिंडदान चत्तम तद्विमानं नभोजातं सर्वानन्दप्रदायकम् अब्दमात्रं स्थितिस्तेषां पिण्डपायसरूपेणा गीताष्टादशकाध्यायैः सप्तशत्याश्चरित्रकैः पावितं यत्तु वै त्रिशताब्दं च तत्स्थितिः र्पणहीना ये दृश्यन्ते भुवि ते सर्वे नारकाज्ञेयाः कुलमेकोत्तरं शतं श्राद्धकर्म महान् धर्मः श्राद्धोऽयं सर्वकारणम् इति श्रुत्वा स गन्धर्वः कलिराजोऽत्र देहिना नत्ववाचन द्रपश्रेष्ठम् प्रसन्नवदनो ही सह सदा भव ममाशुत्वम् तवाहम् द्रपकिं कली मित्र पुष्य मित्र भूवि भवेत् सदा यथा विक्रमराजस्य वहिता लस्यच्च वहिसखा सर्वकार्यकरोऽहं वै तथा तव न संशयः इत्युक्त्या च नृपं धीरं समाधाय स वैकलिः सप्तद्वीपां तथा खण्डान् नभो मार्गाननेकषः स्वपृष्ठस्थाय राज्ञे च दर्शयामास वीर्यवान् आर्यधर्मं कलौ स्थाप्य नष्टभूक्तं स त्यक्त्वा प्राणांश्च यज्ञांशे तेजस्तस्य समागमात् आन्ध्रदेशाद्भवो राजा सुगदो नाम वीर्यवान। विना भूपं च तं देशं दृष्ट्वा राज्यमचीकरत् विंशदब्धं पदं तेन कर्मभूम्यां च सत्कृतं तदन्वये षष्टिनृपाभोवर्बहोमार्गिनः पुष्यमित्रगते राज्ये दशोत्तरशतत्रयम् तस्मिन् काले लयं जग्मोश्चान्द्रदेशनिवासिनः शतार्धाब्धं ततो भूमिर्विना राज्ञा बभुवः नरालुब्धा लुण्ठिताश्चौरदारुणैः दारिद्रमगमन्घोरं विना स्वर्णं च भूरभूत् पुनर्देवश्च भगवान् प्रार्थितस्तानोवाचः देशे कौशलके जातः सूर्यांशाश्च महीपतिः राक्षसरितिख्यातो देवमार्गपरायणः मम ज्ञया स वैराजा भविष्यति महीतले देवलोकानो विष्णोर्देवलोकानुपगमात् रक्षसारीमयोध्यायां स्थापयामा सुरेवतम् आन्ध्रराष्ट्रे च यद्द्रव्यं राक्षसैश्च समाहृतम् तद्द्रव्यं राक्षसाञ्जित्वा ग्रामे ग्रामे चकारसः तारधात्तोरष्टमूल्यं सुवर्णं भुवि तत्कृतम् आराधातोशतं मूल्यं राजत्वं तेन वैकृतम् वैकृतं ताम्रधातोपञ्चमूल्यम् आराधातोश्च तत्कृतम् नागधातो पञ्चमूल्यं भुवि तेनैव निर्मितं ताम्रं पवित्रमधिकं न लौह धा शूल्य मंगो सौ तेन सत्कृत शताब्द मही भुक्त सूर्यलोक तदन्वे षष्टिपा जाता वेद पारायण पुष्यमित्रगते मित्र गते राज्ये चाब्दे सप्तशते गते कौशलावूता भोप्पस्वर्ग मुयो शताब तत्भरमी नृपम विना भूपाश्च भुभुजे देशे देशे च चारागव तत्वरदेशीयो नामना भूपो विशारद आर्य देश मुगम्य लक्ष्य सैन्य समन्वित क्षुद्र भोपान वशी कृत्य मंडली कूव नाना कलैश्च कर्मा विचित्राणी ग्रामे ग्रामे नाश्चकोर वर्ण शंकर मयोवर्णा नाम मात्रेण दृश्यते वैश्यप्राया न आर्याः क्षुद्रप्रायाश्चकारिणः तद्राष्ट्रे मनोजाश्चासन्नाममात्रं सुरार्चकाः षष्टिवर्षं पदं तेन कर्मभूम्यां च सत्कृतम् नृप महीता तदन्वया पुष्य मित्र गते राष्ट्रे शतषोडशायदोरा निधनम जगमुह कल कलिकाले भयानके चतता वर्षा क्षुद्रूपा चूरभ तत्पश्चान्नैषधीराष्ट्रम् कालमाली क्षुद्रभूपान् क्षुद्रभूपान्वशीकृत्ये स्वयं राजा भो वै यमा भुवि नगरी यमो न तटे निर्मितयोजनायातो कालकालेति विश्रुत तत्रार्यदेशभोपानां पूज्य राजा स चभवत् देवान् पितृं तिरस्कृत्य प्रेतपूजां जने जने कालमाली च कृत्वा संस्थितः द्वात्रिंशद्वर्षराज्यं तद् बभूव जनपीडनम् तदन व्यये शश्तिन रूपा प्रेत पूजका शताब्दाम तम अभोद्राज्यम दे शाम नई शदे देशीनाम सखस्राब्दाम तो तत्पश्चात कुशद्र भोपा मही ह्याभूत सुरार्चनम् वेदमार्गः श्रुते मात्रश्चेद्रश्यते पुष्य मित्र गते राज्ये चैकत्रिम शत छते कलां उत्तरे चैव तदा देवाश्च दुखिता कृष्ण चैतन्य मागम्ये नत्वो चुर वचनं भूतले ब्रश्चारा प्रेतमयः शतार्द्धद् प्रजीविनः देवान् पित्रम् स्तिरस्कृत्ये विशाचान पूजयन्ति वै ग्रामे ग्रामे च कुक्नानि पूजितानि नरार्थभवि दृश्यंते स्मा भीरत्येव दुखिताश्चेन नराभ्रुषम पिशाचाश्च डाकिनी शाकिनी गणाः स्वपूजाभिर्मदान्धाश्च निन्दयन्ति सुरान् पितॄन् अतोऽस्मान् दुर्बलान् विद्धि सबलान् भूतनायकान् कृपया पाहि न स्वामिन् चरणागतवत्सल इति श्रुत्वा स यज्ञांश नदीहोपवनि स्थितः नम्रभूतान् सुरान् प्राह महीपतिः पुरञ्जयो ब्रह्मपरस्तस्य पत्नी पुरञ्जनी मदाज्ञया तयो पुत्र भविष्यति महाबलः विश्वस्फोर्जिरिति प्रख्यात तो ब्रह्म मार्ग पर गुणी वचने तस्मिन् गर्भं दत्ते पुरंजनी दश मसातरे जातो विश्वस्फूर्जीर महाबल जातमात्रे सुते तस्मिन् वागुवाचा शरीरिणी पुष्य मित्रो यथाचासीत् वर्णधर्म प्रवर्तकः तथा यम बालक को जातो करिष्यति परो, परो वर्णान कलिंदये दो मद्रकान प्रजाश्च ब्रह्म भूयिष्ठा स्थापयिष्यति दुर्मति वीर्यवान क्षत्र मुत्सद्ये पद्मवत्या सभी त्याकाशवच श्रुत्वा सन्नृपस्तु पुरञ्जयः ददौ दानं क्षुधार्तेभ्योऽ तिथिभ्यः सपरिच्छदः अष्टवर्षसहस्राणि चाष्टवर्षशतानि च चा। कर्मभूम्यां कलप्राप्ते व्यतीतानि तदा विश्वस्फूर्जिर्नृपश्चासीन् महाबुद्धो महाबलः क्षुद्रभूपान् वशीकृत्य सर्ववर्णान् नरांस्तदा स्थापयामास वै ब्रह्मे वर्णे ब्रह्मपरायणे क्षत्रवेक्षूद्रकावर्णाः पिशाचावर्णशङ्कराः गुरुण्डाद्यास्ततां लेच्छा भ्रमणस्ते बुवि संध्यातर्पण देवा पूजा विधक्रिया चक्रोस्ते वेद विधिभोजनशीलिष्टिवर्ष राज्य सम्यकृत मुणे

विस्मिताश्च सुरः सर्वे यज्ञांशं शरणं ययोः तदुक्तं कारणं ज्ञात्वा शक्रपुत्र उवचतान् वेदो नारायणः साक्षात् विवेकी हंसरूपवान् नृणां च युगभेदेन वर्णभेदं चकारः तद्गुण ब्राह्मणो वर्णः क्षत्रियस्तु रजो गुणः तमो गुणस्तथवैष्यो गुणसां यत्तु शुद्रकः तृप्तिं यान्ति पितुर्वृन्द ब्रह्मणैः क्षत्रियै सुराः वैश्यैश्च यक्ष क्षुद्रैर्दैत्याश्च दानवाः एकवर्णे च चत्वारो वर्णाकायस्त एव सः होत्तप्रेतपिशाचाद्याः कायस्तैस्तर्पिता सदा ब्रह्मवर्णे तु वर्णाश्च स्थिताश्चत्वारि साम्प्रतम् ब्रह्मशङ्करवर्णोऽयं तेभ्यः पूर्वं हि दानवाः अर्धतृप्तभविष्यन्ति स्वर्गवासिनः अतोऽहं च कलुघोरे युष्मदर्थे महीतले सौराष्टनृपतेर्गेऽहं स्वां शाध्यास्यामि भोसुराः इत्युक्त्वा स च यज्ञांशः सोमनाथकलैकया नाम्ना बभूव तद्गेः सौराष्ट्रनगरी स्थितः जित्वा भोपान् स्वयं राज्यं चकाराब्धितटे मुदा क्षत्रवर्णमयी भूमेस्तदा जाता सोमनाथसवैयज्ञैः सुरान् सर्वान् तर्पयत् शताब्दं चकृतं राज्यं तेन देवप्रसादतः तस्य राज्यमयं संवदभवल्लोकविश्रुतं तदन्वये सार्धशतं भोपाश्चासन् सुरप्रियाः अयोताब्दान्तरे किञ्चेदधिक्ये च सुखप्रदाः कर्मभूम्यां कलौ प्राप्ते हयना अयोतत्रयम् व्यतीतं च ततो दैत्यदुःखिताकलिमब्रुवन् पुरसमाभिशताब्दं च तपसा वै महेश्वरः तुष्टीकृतस्तदास्मभ्यं भवान् दत्तो हि तेन अर्धभागं विज्रमयम् अर्धभागं च कोमलं तवाङ्गं सुन्दरं कलेस्मान् रक्ष दुःखितान् इति श्रुत्वा च विवर्धनः स्वां साजन्मकलप्राप्य गुर्जरे देशदारुणे अभिरी नाम सिंहमांसाषणखला तस्य यो नौ समागम्य राहुर्नाम स चभवत् यथा राहुर्नभो मार्गे दारुणो हि विधुन्तुदः दा। तथा राहु कलेरश भुवि जातुद जातमात्रे सुते तस्मि कंप महान भूत विपरीत ग्रह सर्वे जनयंति महद्भय तद्भया सकल देवास्तवा मूर्ति सम महेंद्रं शरणं जगमोहो सुमेरुगिरि मूर्धनि तदर्थे भगवान चक्रस्तुष्टाव जगदम्बिका कन्यामूर्ति मई देवी सुरान प्राग शिवंकरी ममांग दर्शना देवा क्षुत्रुभ्याम च विनाशद भवद्वं च ततो यूयं तत्पराः इति श्रुत्वा तु ते देवा हर्षितासम्बमु आभीरीतनयो राहुः कृत्वा राज्यं शतं समाः त्यक्त्वा प्राणान्कलौ लीनां भभोव मुनिसत्तमा तदन्वये सार्धशतम् अयोथाब्दान्तरे भवत् महामदमतं घोरं चिरकालाद्विनाशितं तैः पुनश्चोर्धृतं भूमौ तैः पुनश्चोद्धृतं भूमौ सर्वे म्लेच्छा भूवीरे न वेदाश्च न देवाश्च न वर्णाश्च कलयुगे दृश्यन्ते न च कलिकाले तदन्वये द्विजशेषा सहस्राश्च पुनरर्बुदमूर्धनीम् द्वादशाहम प्रयत्ने न देवानाराधि तुम क्षमा अर्बुदच्च समुद्भूत राजन्य कड्ग चर्म ध्रोक जित्वाम लिच्चान दुराधर्शान भूत पंचयो जनमानास भूमिरात्म विवरुद्धये निर्मिता तेन न नामना चार्वपुरी स्मृता शनि शनि रायकुलम पुनस्तत्त्रेव वर्धा शतार्धाभ्यं भ्रायत्ने तेन ते न राज्यम महत्क्रोतम तदन्त्ये सार्धशतम् रुपाश्चा अयुताब्दान्तरे वीरा म्लिच्चमित्राश्च शङ्कराः घोरा नाम मात्रार्यमार्गगाः तदा मलयदेशस्तैर्म्लिच्चैर्लक्ष्यप्रमाणकैः आरुदार्यैः समं युद्धम् अभवल्लोमहर्षणम् वर्षमात्रान्तरे जित्वा मालवस्था मालवस्थामहाबलाः मण्डलीकपदातैश्च मुक्तमार्यै समन्ततः चत्वारिंशत्सहस्राणि वर्षाणि जगतीतले म्लिच्च भुपश्च शतशा भभोव स्वल्पजीविनः पञ्चविंशत्सहस्राणि तेषां संख्या च भुभुजा एतत्पुण्यमयीपालाः पूर्वजन्मत्तपोद्भवाः तेषां लीला च मुनिभिः पुराणेषु प्रकीर्तिता नानासंवत्करा सर्वे पैशा च धर्मदूषकाः नवत्यब्दसहस्राणी व्यतीतानि कलयुगे जातम् लेच्छ मयि भूमिर् अलक्ष्मीस्तु जने जने जातम् लेच्छ मयि भूमिर् अलक्ष्मीस्तु जने जने इति श्री भविष्य महापुराणे प्रतिसर्ग पर्वणि चतुर्युग खंडा पर प्रिया कलियुगे इतिहास समुच्चय वर्णनम नाम त्रयो विंशो अध्यायः